शब्द इति चेत् नातः प्रभवात् प्रत्यक्षानुमानाभ्याम् अत्र शब्दे विरोधः इति विरोध इत्यस्य विकर्षः क्रियते। विरोधः कर्मणि इति चेत् न अनेक प्रतिपत्तेर्दर्शनात् भवतु नाम कर्मणि विरोधः, शब्दे तु विरोधः न स्यात्। तो एवं प्राप्ते शब्द इति चेत् शब्दे तर्हि एव अत्र सप्तम्यन्तं कृतं। शब्द इति शब्दे अनेन सूत्रे शब्द इति सप्तम्यन्तं पदं विरोध इत्यस्य पूर्वसूत्राद् अपकृष्टस्य तत्र अन्वयः। वैदिकानाम् इन्द्रादिशब्दानां विग्रह विशिष्टवाचित्वेपि अभ्युपगम्यमाने विग्रहनाशे तेषाम् अर्थशून्यत्वलक्षणो विरोधः प्रसज्येत। यदि इन्द्रादीनां तत्र भवति इन्द्रादीनां श्वेत ऐरावतारूढः वज्रहस्तः वज्रविधं गोविधं वज्रबाहुं जयन्तं मजमा प्रमृणन्तं ओजसा ईदृशं विग्रहवन्तं यदि इन्द्रस्य विग्रहात्मकत्वम् इन्द्रस्य स्वीक्रियते तर्हि किं स्यात्? विग्रहनाशे ते अर्थशून्यत्वलक्षणो विरोधः प्रसज्येत। यदि ईदृशे विग्रहे प्रणष्टे ईदृशे विग्रहे इन्द्रः नाम किमपि नावशिष्यत ननु नायं दोषः। इन्द्रादिविग्रहाणां शिवविग्रह नित्यत्वोपपत्तेः। विग्रहादीनां यथा शिवः विष्णुः इत्यादीनां विग्रहवत् इन्द्रस्यापि विग्रहस्य नित्यत्वं वर्तते। और यदि अनित्यत्वपक्षे अपि कदाचित् अर्थसत्ता एव सत्तया एव पाण्डवादिशब्दानाम् इव अर्थवत्वोपपत्तेः। पाण्डवाः इदानीं न सन्ति, ते तु द्वापरान्ते दिवङ्गताः, किन्तु इदानीं पाण्डवाः इति पदेन पाण्डव इति शब्देन पाण्डवानाम् अर्थस्फुरणापि भवति। तो एवं पाण्डवादि शब्दवत् इन्द्रादीनामपि तथैव स्यात्। अनित्यत्वेपि सार्वकालिकार्थापेक्षायामपि गवादिशब्दवज्जातिशब्दत्वोपपत्तेः इत्यभिप्रायेण पृच्छति कथम्? कथं देवानां सावयवत्वाद् अनित्यत्वं सहजमेव। यदि सावयवत्वाद् अनित्यत्वं तत्र कृतिः अत्र तेधा वर्तते। आकृतिः, जातिः, कृतिः और व्यक्तिः। यह से अस्माभिः विस्तरेण अस्य विवेचनं कृतम्। अद्य किमपि केवलं ये शिवार्गमणिदीपिका अवलोक्यते। त्रुटिताक्षरैः अत्र शब्द इति चेत् नातः प्रभवात् अस्माकं भाष्यकारैः तु अस्य किं स्फोटवाद निराकरणे अत्र स्फोटवादः निराकृतम्। अस्मिन् अस्य सूत्रे सर्वान्ते तत्र पिपीलिका रामचन्द्र शर्मा महाभागाः सन्ति, तत्र भाष्ये पिपीलिका सरणिन्यायेन शब्दस्य अन्योन्य अग्रिमे अर्थस्य समर्पकत्वे सति एवं तत्र स्फोटवादः, यत् वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, तत्र अखण्ड वर्ण पदवाक्यस्फोटादीनाम् अत्र एतेषां निराकरणं कृतम्। वैदिके इन्द्रादिशब्दानाम् अर्थशून्यत्वम् अनित्यत्वं वा स्यात्। अनित्यत्वे च पौरुषेयत्वेन विधिनिषेधवाक्यानाम् अप्रामाण्यम्। यदि अनित्यत्वम् और पौरुषेयत्वं तो तर्हि विधिनिषेधवाक्यानाम् अपि प्रामाण्यं न भविष्यति। अतस्तत्प्रयुक्तकर्मणां च असिद्धिः इति
अनेकानर्थापत्तिः। तो एवं अनित्यत्व पक्षे बहूनाम अनर्थानां प्रसंगः आयाति। ततो वैदिक शब्द विरोधस्य परिहाराय विग्रहवत्वं देवानाम् अंगीकार्यम्। वैदिक शब्द विरोधस्य वैदिक शब्दस्य नित्यत्वं वैदिक इंद्रादि शब्दानाम् अर्थशून्यत्वम् अनित्यत्वं वा स्यात्। कथं स्यात्? नष्टे विग्रहे। यतो हि शब्दस्य अर्थेन औत्पत्तिकः अर्थः औत्पत्तिकः संबंधः। तो तेन नष्टे इंद्रे अर्थे नष्टे शब्दमपि नष्ट, शब्दः अपि नष्टः। अतो वैदिकादेव इंद्रादि शब्दात् इंद्रादि अर्थ सृष्टेः इति चेत न। तो तत्र देवानाम् अनंगीकार्यं विग्रहवत्वं देवानाम् अनंगीकार्यं। तो विग्रहवत्वं न भवति, किन्तु कदानीं न भवति यावत् इंद्रादिपदेभ्यः इंद्रादि अर्थस्य सृष्टिर्न भवति। गवादि शब्दवत् आकृतिवाचकत्वमेव इंद्रादि शब्दानाम् उच्यते। आकृतिः इंद्राणाम् आकृतिवाचकत्वं यथा कुलालो घटादि शब्दात् मनसि परिवर्तमानं तत्तदाकारं स्मृत्वा घटादिकं सृजति, तथा पूर्वस्मिन् इंद्रादौ विनष्टे वैदिकादिन्द्रादि शब्दात् ब्रह्मा पूर्वेन्द्रादि आकृति विशेषं स्मृत्वा तदाकारम् अपरम् इंद्रादिकं सृजति। यथा पूर्वमकल्पयत् इत्यनेन यथा पूर्वं नाम तथा आकारम्। इंद्रादिपदानां वैदिकस्य पदस्य नित्यत्वात् न भवति क्वापि तत्र विपरिलोपः, किन्तु तस्य अर्थेन औत्पत्तिकसम्बन्धात् सृष्टिकाले पूर्वमेव विद्यमानानाम् इंद्रादिपदेभ्यः एव इंद्रादिव्यक्तीनां न इंद्रादीनां सृष्टिर्भवति। अतैव अविरोधः। तत्र किं प्रमाणं? श्रुतिस्मृतिश्च। प्रत्यक्षानुमानाभ्याम् इत्यत्र अस्मिन् अत्र प्राकरणिकोऽयम् अर्थः वर्तते। सर्वत्र पुरापि एकवारम् एवं विधा विभ्रमः जातः। औत्पत्तिकः प्रत्यक्षानुमानाभ्यां प्रत्यक्षा श्रुतिः अनुमानं स्मृतिः। तत् प्राकरणिकोऽयम् अर्थः अत्रैव अस्मिन्नेव प्रसंगे एव मोहनीयं, सर्वत्र नहीं। तो श्रुति स्मृतिश्च तथा ही। तो श्रुति किम? वेदेन रूपे व्यकरोत सता सती प्रजापतिः स भूरिति व्याहरत स भूमिमसृजत इत्यादि ही श्रुति। प्रत्यक्षम सर्वेषां स च नामानि कर्माणि च पृथक् पृथक् वेद शब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे स ब्रह्मा सर्वेषां नामानि कर्माणि पृथक् पृथक् वेद शब्देभ्यो वेदोक्त शब्देभ्य नित्य निरपेक्ष रवस्य रवे यद इंद्रादिपदानाम् अग्निरित्यादिपदानां पदे इंद्रादिपदेषु वर्तमानेषु सत्सु एव तेभ्यः पदेभ्यः अग्न्यादीनां सृष्टिम् अकरोत् इति स्मृतिः, अर्थात् अनुमानम्। ननु भवेदेतद् सर्वम् उपपन्नम् यदि वेदशब्देभ्यः तदर्थानुसन्धानपूर्वकं चतुर्मुखः सर्वे ससर्ज इत्यत्र किञ्चित् प्रमाणं स्यात्। तत्र प्रमाणं तु नास्ति। वस्तुसिद्धिः केवलं प्रतिज्ञामात्रेण न भवति। तो ब्रह्मा प्रत्यक्षादिभ्यः तत्सर्वम् असृजत इत्यस्मिन् किं प्रमाणं? प्रमाणम् उच्यते। प्रमाणं मुक्तं श्रीकण्ठाचार्येण न बादरायणेन प्रत्यक्षानुमानाभ्याम् इति सूत्रम् अर्थतो व्याचक्षाणाः परिहरति श्रुतिस्मृतिश्चेति। सता सती सदसती चेतना चेतन रूपे व्याकरोत देवमनुष्यादि रूपेण भूभूधर सरित समुद्रादि रूपेण विविधान्यकरोद इत्यर्थः। इत्यादि श्रुतिश्च। इत्यादि श्रुति ये सता सती सदसती चेतना चेतने रूपे इति
एकाचित् श्रुतिः अत्र वर्तते कस्मिंश्चित् शाखायां सृष्टिप्रक्रियायाः निरूपणम् एवं कृतम् अत एव श्रुतिः इति प्रोक्तम्। सता सति इत्यादि श्रुतिरिति आदिशब्देन स भुव इति व्याहरत्। अत्र भू इति व्याहरत्। भुव इति व्याहरत् सौन्दरिक्षम् असृजत इत्याद्याः श्रुतयो गृह्यन्ते। भूर्भुवस्वरोमिति शब्दाः पृथिव्यन्तरिक्ष दिव्यलोक वाचकाः। भूरादिशब्देषु विद्यमानेषु सतुषु अपि पृथिवी अंतरिक्ष द्युलोकादीनां सृष्टिर्भवति इत्यादि भूर्भुवस्वरोमिति शब्दाः पृथिव्यन्तरिक्ष स्वर्गलोकवाचकाः तथा च तत्लोकानाम् अभिः तत्तन्नाम प्रवृत्तिनिमित्तभूतानां भूतान असाधारणाकृति विशेष अननुसन्धाय भूलोकादीना असृजत इत्यर्थः। सर्वेषां च नामानि इंद्रियाणि कर्माणि इंद्रियादीनि सर्वेषाम् असृजत। सर्वेषां नामानि इंद्रियाणि कर्माणि इंद्रादि साधारण त्रैलोक्याधिपत्यं पत्यादीनि पृथक संस्थाः वेद शब्दे पृथक संस्था पृथक संस्थानि सहस्राक्षत्वादि विशिष्ट विशिष्टान असाधारणान आकृति विशेषान् इत्यादि स्मृतिरिति। तो स्मृतिभ्यः वेदशब्देभ्यः एव आदौ पृथक संस्थाश्च निर्ममे। अतएव अतः शब्दात् शब्द इति चेत न शब्दे विरोधः इति चेत न प्रत्यक्षानुमानाभ्याम् इति सूत्रस्य एतावता ये श्रीखण्डभाष्यम् आसीत्। अत्र माभूद अर्थ इदानीं पय्यदीक्षितेन माभूदर्थद्वारको वैदिकशब्दे विरोधः शब्दद्वारकस्तु स्यात् कर्मणि विरोधः इति पक्षः तु स्वीक्रियते वादिना पूर्वपक्षेण। शब्दे तु विरोधः न भवितव्यः। तो शब्दस्यापि अत्र शब्ददृष्ट्या वैदिकशब्दे अर्थद्वारको विरोधः यद्यपि माभूत् न भवेत् माभूत् शब्दद्वारकस्तु अर्थद्वारकः विरोधः माभूत् शब्दद्वारकस्तु स्यातेव मंत्रार्थवादानां हि प्रतीयमाने अर्थे प्रामाण्यम् उपपादितम्। मंत्रकृतो वृणीते संहिताकार पदकार सूत्रकार ब्राह्मणकाराणां विश्वामित्रस्य सूक्तं भवति इत्यादि प्रमाणात् वेदस्य अपौरुषेयत्वम् अनिवार्यम् इत्याशंका निराकरणार्थं सूत्रम्। तो वेदस्य अपौरुषेयत्वम् अनिवार्यम् इति वेदस्य अनिवार्य गतः वा रामचंद्र शर्मा वा अत्र ये वेदानाम् अनिवार्यत्वं वेदानाम् अपौरुषेयत्वम् अनिवार्यम् इति आशंका निराकरणार्थं सूत्रं वर्तते। अत एव च नित्यत्वम्। यतोहि शब्दार्थसम्बन्धात् इत्यः तत्र अर्थसम्बन्धेन तत्र शब्दस्य नित्यत्वं पुनः नित्यत्वा स्वीकारे तत्र तादृशशब्दार्थसम्बन्धस्य केनापि रूपेण कर्तुं न शक्यते। अतः अगत्या शब्दार्थसम्बन्धस्य नित्यत्वम् अङ्गीकार्यमेव। अन्यथा अनुपपत्तिः। नित्य अनित्यः शब्दः केन उत्पादितः अर्थसम्बन्धः केन उपस्थापितः इति सर्वे प्रश्नाः असमाधीयमानाः आद्यन्तिकरूपया शब्दस्य अत्र शंका वेदस्य प्रामाण्यात् तत्र वेदस्य अपौरुषेयत्वम् अनिवार्यम् इत्यत्र शंका भवति आशंका भवति। यद्वा प्रामाण्यात् वेदस्य अपौरुषेयत्वम् अनिवार्यम् इति अत्र शंका भवति। तस्य निराकरणं क्रियते। यद्वा वेदस्य अपौरुषेयत्वम् अनिवार्यम् इत्यत्र आशंकायाः निराकरणं भवति।
एवं यदस्य पौरुषेयत्वम् अनिवार्यं न भवितुमर्हति शब्दत्वात् शब्दानां तत्तत्कण्ठतालवाद्यविघातजन्यध्वनिविशेषेण रूपेण उत्पद्यमानत्वात् अपौरुषेयत्वं कदापि न शेष्यति इत्यादयः यः पूर्वपक्षिणां शङ्काः तासां सर्वासां निवारणार्थं वेदानां नित्यत्वम् अत्र सूत्रेण प्रस्थाप्यते मन्ये इत्येव ये तात्पर्यम्। आशंका अनिवार्य आशंका अपौरुषेयत्व से अनिवार्यत्वे आशंका भवति। एवं एवं निवारणं यदि क्रियते चेत् न कर्तुं शक्यते। अत एव च नित्यत्वम्। अतएव मंत्रकृतो वृणीते विश्वामित्रस्य सूक्तं भवति इति विश्वामित्रादीनां मंत्रकृत्वेपि विश्वामित्रादिशब्दानाम् आकृतिनिमित्तत्वेन मंत्रब्राह्मणमयस्य वेदस्य नित्यत्वम् उपपद्यते। श्रीकण्ठाचार्यमतेपि मंत्रब्राह्मणयोर्वेद नामधेयः इत्येव स्वीक्रियते। विश्वामित्रादिशब्दानाम् आकृतिनिमित्तत्वेन मंत्रब्राह्मणमयस्य वेदस्य नित्यत्वम् उपपद्यते यतो ब्रह्मा वैदिकात् शब्दात् अर्थं स्मृत्वा सृजति। अनधीतमन्त्रादिदर्शन शक्तत्वात् ब्रह्मादीनां तत्र भवत्येव तेने ब्रह्म हृदयादि कवये शब्दब्रह्मावच्छिन्न चैतन्यस्य स्फुरणायाः सति तत्र यत्किमपि मंत्रजातं वर्तते मंत्रसंहिता जातं तद्ब्रह्मणे अर्थपूर्वकं स्वतः एव स्फुरति। यो वै ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तम् देवमात्मबुद्धिप्रकाश स एव देवः यः ब्रह्माणं विदधाति ब्रह्मणे ब्रह्मणः हृदये वैदिकं ज्ञानम् अर्थात् शब्दब्रह्मावच्छिन्नं चैतन्यं सञ्चारयति स एव अस्मदादीनां व्यष्टिपक्षे अस्मदादीनां बुद्ध्यादीनां प्रकाशकः। सत्यं सत्यमाचार्य। आत्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। तथा च पूर्वविश्वामित्रादीनाम् आकृतिविशेषाः तत्तद्वैदिकशब्दैः स्मृत्वा तदाकारान् एव अपरान् तत्तत्शक्तिविशेषयुक्तान् ब्रह्मा नैमित्तिके प्रलये गते सृजति। नैमित्तिके प्रलये गते नाम नैमित्तिकप्रलय भूतादि चतुर्विध प्रलयस्य अत्यये एतान् सृजति। ये च अनधीत्यैव तान् मन्त्रान् अखिलान् पठन्ति अतः तेषां मन्त्रादिकर्तृत्वं वेदनित्यत्वं च। ते च ते नाम ते ब्रह्मादयः वा विश्वामित्रादयः। एवम् आचार्य। ये ते च पुरापि विशुद्धसत्त्व इत्तद्देवानां सत्त्वप्रधानत्वात् तत्र उपनयन गुरुकुलवासादि नियममन्तरेणैव जन्मना प्रतिभात वेदार्थाः भवन्ति देवाः इति तत्र देवानां वैदुष्य अधिकारे अर्थित्वे वैदुष्ये और अंतिमः शास्त्रेण अपर्युदस्तत्वे अधिकारत्वं साधयितुं तत्र मीमांसितम् अस्माभिः। ननु विश्वामित्रादिशब्दानाम् आकृतिनिमित्तहेतुत्वानां कथम उद्भावितवेदानित्यत्वशङ्का परिहारलाभः। अच्छा, ये तत्र आशंका निराकरणार्थम् आशंका कदाचित् एभ्यः किं नामधेयः पूर्वपक्षिणः आशंका तत्र पूर्वपक्षिणः अत्र मीमांसकैकदेशिनः नैयायिका वा भवितुमर्हन्ति। तेषां मते एव अपौरुषेयत्व निराकरणे अपौरुषेयत्वे आशंका क्रियते। एवमेव आचार्य। अस्माभिस्तु नैयायिकैः ईश्वरप्रयुक्तत्वात् अन्वर्थं क्रियते यो हि ब्रह्माणं विदधाति पूर्वं तर्हि यो विदधाति सः कः स एव ईश्वरः। तत्पूर्वकत्वात् पौरुषेयत्वसिद्धिः प्रवाह नित्यता च अङ्गीक्रियते आन् पूर्व्याः तत्र व्यतिरेको नास्ति। एकान्तपुण्डरीकाः सर्वेषां प्रहिणोति इति पदं कस्मिन् अर्थे प्रयुक्तम्? प्रहिणोति तत्र सम्प्रेषयति इत्यर्थः। प्रहिणोति यथा गुरुः
शक्तिपातेन शिष्ये यत्किञ्चित् विद्याविशेषं सम्प्रेषयति तथैव इत्यर्थः। एवमपि दृश्यते, लोके भी दृश्यते ये अतीव गुरवः स्वानुग्रहमात्रेणैव शिष्य हृदये बुद्ध्यादौ सम्पूर्णं वेदार्थ महातात्पर्यम् अपि सञ्चारयितुं शक्नुवन्ति। सत्यम् आचार्य, सत्यम्। ततश्च विश्वामित्रादीनामपि वेदशब्देभ्यः पूर्वकल्पस्थितविश्वामित्रादीनां नाम रूप कृत्य विशेषान् अनुसन्धाय तथैव सृष्टत्वलाभे सति अतीत वर्तमान कल्पगताः सर्वेपि विश्वामित्रादयः विश्वामित्रादि पदप्रापक पूर्वकल्पानुष्ठित पुण्यवशात् विश्वामित्र सूक्तादीन् अनधीत्यैव पश्यन्ति इति तत्तत् सूक्तादि दृष्टृत्वमेव तत्तत् कर्तृत्वं न पूर्विका अभिनव सूक्तादि कर्तृत्वम् इति पर्यवसिष्यते। विश्वामित्रादीनामपि विश्वामित्रादि पदप्रापकत्वं भवति पूर्वकल्प अनुष्ठितं पुण्यम्। तत्र पुण्येनैव सर्वत्र विश्वस्मेय विश्वं हवा अस्य मित्रं भवति यो विश्वामित्रस्य विश्वामित्रत्वं वेद। तो एवं विश्वामित्रस्य सम्पूर्णस्य विश्वस्य मित्रत्वं पुण्येनैव भवति। नो चेत् सर्वत्र क्वचित् तत्र किं भवति येषां प्रिया प्रिय उदासीन इति तारतम्येन सर्वेषाम् एव भवत्येव प्रपञ्चे प्रसक्तिः। एवम् एवम् आचार्य। सृष्टित्वलाभे सति अतीत वर्तमान कल्पगता सर्वेपि विश्वामित्रादय विश्वामित्रादि पदप्रापक पूर्वकल्पानुष्ठित पुण्यवशात् विश्वामित्र सूक्तादि अनधीत्य विश्वामित्र सूक्तादीन् अनधीत्य यैव पश्यन्ति इति तत्तत् सूक्तादि दृष्टत्वमेव तत्तत् कर्तृत्वम् येषां दृष्टत्वमेव तत्तत् कर्तृत्वम् न तु पूर्वानुपूर्विका अभिनव सूक्तादि कर्तृत्वम् इति पर्यवस्यति। नो चेत् वेदस्य अनित्यत्वं प्रसङ्गः स्यात्। विश्वामित्र शब्दस्य व्युत्पत्ति लभ्य अर्थः तु विश्वस्य अमित्रः इति विश्वामित्रः मित्रे चरसो इति सूत्रं निधाय पाणिनिना विश्वस्य मित्रम् इति अर्थः कृतः, किन्तु मूलार्थः न अवगन्तुं शक्यते किम्? विश्वामिये शताध्वानीय ब्राह्मणे शतपथ ब्राह्मणे एवं लिखितम्। विश्वामित्रं विश्वामित्रस्य व्युत्पत्तिको अर्थः शतपथ ब्राह्मणे वर्तते। तत्र तत्सूक्तादि दृष्टत्वमेव तत्तत् कर्तृत्वं नत्वानुपूर्वै जातं वेदानाम् अनेक ऋषिकर्तृत्वे वेदशब्देभ्यः। अत्र पुनः वेदानाम् अनेक कर्तृत्व विषये शंका क्रियते। वेदानाम् अनेक ऋषिकर्तृत्वे वेदशब्देभ्यस्तत्तत् कृत्या विशेषान् अनुसन्धाय तेषां ऋषीणां सृष्टित्वानुपपत्तेः इत्यत एव इति हेतुलब्धम् अर्थमाह तथा चेति। ये मंत्रादि कर्तृत्वम् अत्र मंत्रादि दृष्टत्वम् एव तावत् कर्तृत्वम् इति अपय्य दीक्षितेन प्रतिपादितम्। उत्तरसूत्रम् अवतारयति। भवतु एवम् इति चतुर्मुखस्य स्वमानेन परार्धद्वयरूप शतजीविनः चतुर्युगसहस्रैक अवान्तरकल्पस्यावसाने तावत् काल प्रमाण रात्रिनैमित्तिकी प्रलयः। ब्रह्मणः दैनन्दिन दिन प्रलये चतुर्युग सहस्र रूपैक दिवसात्मक अवान्तरकल्पस्यावसाने रात्रिनैमित्तिक प्रलयः यत्र भूर्भुवस्वरिति त्रैलोक्यं नश्यति। अत्र नश अदर्शने अर्थे प्रोक्तम्। महरलोकादयः तिष्ठन्ति। तदीय वर्ष शतवर्षावसाने तावत् प्रमाणः कालः प्राकृतः लयः। तत्र ब्रह्माण्डादिकं सर्वं नश्यति
प्रकृतिमात्रम् अवशिष्यते। अत्र वै नैमित्तिकप्रलये भौतवेदस्य अवस्थानं प्राकृतप्रलये तु तन्न सम्भव्यते। तर्हि पौराणिकेषु मत्स्य अवतार प्रसंगे मत्स्येन भगवता वैदिकः येषां मते कारणार्णवे वेदः तत्र नावशिष्यते तत्र एवं रूपकं वर्तते। मत्स्यरूपेण भगवता वेदः ऋगादीन् धारितानि, अर्थात प्रलयेपि वेदस्य नित्यत्वं यथावत् वर्तते। तावत् काल प्रमाण। अच्छा, अत्र ब्रह्मांडादिकं सर्वं नश्यति और नैमित्तिक प्रलये भौत वेदस्य अवस्थानं प्राकृत प्रलये इदानीं ब्रह्मणः परिवृत्तिर्भवति। चतुर्मुख सहस्रेण विष्णोस्तु घटिका स्मृता। विष्णोः एकस्मिन्नेव घटिकायां एकसहस्र ब्रह्माणः परिवर्त्यन्ते। एकसहस्र ब्रह्मणां परिवर्तने तदनन्तरं यत् नैमित्तिकं प्रलयं प्रति ब्रह्मणः स्व आयुषः पर्यवसाने द्वितीयस्य च जन्मात् पूर्वं यत् नैमित्तिकं प्रलय तत्र किं भवति प्राकृतं प्रलयः, तस्मिन् प्रलये वेदस्य स्थितिः न सिद्ध्यति। न च प्राकृत प्रलयान्तर जगत सृष्टिपि प्रागुदाहृत श्रुति स्मृतिभ्यां वेद शब्द प्रभवत्वावगमात् प्राकृत नैमित्तिक प्रलयेपि तदवस्थानम् उपपादनीयम् इति वाच्यम्। प्रकृतिमात्रावशेषे काले कथमपि तदुपादानासंभवात् उदाहृत श्रुति स्मृत्योर नैमित्तिक प्रलयानंतर भावी अवांतर सृष्टि विषयत्वोपपत्तेः ऋषीणां नामधेयानि याश्च वेदेषु दृष्टयः शर्वर्यन्ते प्रसूतानां तान्येवैभ्यो ददात्यजः। वेदेषु दृष्टयः शर्वर्यन्ते प्रसूतानां, शर्वरेः वेदस्व कालमानेन ब्रह्मणः रात्र्यवसाने पुनः तान् ददाति। स्वयं च सुप्तप्रतिबुद्धन्यायेन वैदिकं ज्ञानं ब्रह्म आसादयति, पुनः प्रतिस्मरति और तदनन्तरं ये प्रसूताः सृष्ट्यादौ ये जायन्ते इंद्रादयः तेषां कृते तज्ज्ञानं वितरति। प्रकृतिमात्रावशेषे काले कथमपि तदुपादानासंभवात्। तत्र प्राकृते प्रलये केवलं प्रकृतिरवशिष्यते, तो तत्र प्रकृतेः अवशिष्टायां तत्र किमपि वेदादि तत्सर्वं नष्टं स्यात्। तो कुतस्मात् पुनः एतेषां सृष्टिः भवति। ऋषीणां नामधेयानि तत्र इति स्मृतौ शर्वर्यन्त इति विशेषणेन अवान्तरकल्प विषयत्व स्पष्टीकरणाश्च। ये शर्वर्यन्तः प्रलयात्ययः, प्रलयान्ते इत्येवस्य अर्थः क्रियते। एवं विधः अर्थः यदि क्रियते तर्हि न कोऽपि न क्वाप्यसमञ्जसः। तस्मात् पूर्वसूत्रोपवर्णितम् अत एव च नित्यत्वम् अस्मिन् सूत्रे वेद नित्यत्वम् अनुपपन्नम् इति शङ्काभिप्रायः। ब्रह्मादौ वेदाख्य शब्दे च विनष्टे कथं वेद नित्यत्वम् इत्यतः। अतएव नित्यत्वम् इत्यस्मिन् ये शंका संपूर्णे ये सूत्रे पूर्वपक्षः वर्तते। तो कथं वेद नित्यत्वम् इत्यतः तत् अस्यैव पूर्वपक्षस्य उपोदोलकत्वेन द्वितीयं सूत्रं प्रवृत्तम्। समाननामरूपत्वात् च आवृत्तौ अपि विरोधो दर्शनात् स्मृतेश्च। समाननामरूपत्वात् च आवृत्तौ अपि अविरोधः दर्शनात् स्मृतेश्च। सृज्ञानां समाननामरूपत्वादेव प्राकृतप्रलयावृत्तौ अपि अविरोधः। तो तत्र पुरा यथा पूर्वं सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् सूर्याचन्द्रमसौ इति सूर्यपदवाच्यं चन्द्रपदवाच्यं यथा पूर्वं तत्र प्राक्तने
सृष्टे प्रलये प्रलयात् पूर्वं यथा ते आसन् तथैव सूर्यादिपदेभ्यः और चंद्रमा इत्यादिपदेभ्यः एतेषां सृष्टिर्भवति। सृज्यानां तथा ही सर्वज्ञः सर्वशक्तिकः विश्वाधिकः परमेश्वरः आदिकर्ता पूर्व प्रपंच संस्थानं स्मृत्वा तदाकारमेव पुनः प्रपंचम सृजति। तो अत्रापि ब्रह्मादीनां तत्र भवति अभेदादेव। अंतराधिकरणे सूर्यमंडलान्तरवर्ती हिरण्मयः पुरुषः यदवा हिरण्यगर्भः हिरण्यगर्भस्य जगदादिकर्तृत्वं जगज्जनवादि हेतुत्वं तत्र आपाततः परमेश्वरस्यैव भवति। प्रतिभुवः अधमरण्यत्वादिवत् इति महार्धमञ्जरीकारमते प्रतिभुवः तत्र केवलम् एतेषां भवति निमित्तमेव तावत्। और परमेश्वर सर्वज्ञः सर्वशक्तिः विश्वाधिकः विश्वाधिकः विश्वोत्तीर्णः परमेश्वरः आदिकर्ता पूर्व प्रपंच संस्थानं स्मृत्वा तदाकारमेव पुनः प्रपंचम सृजति। ईश्वर प्रतिभिज्ञायां यद्यपि शुद्ध विद्यायाः शुद्ध विद्यास्थानीय हिरण्यगर्भस्य ब्रह्मणः एव जगत्कर्तृत्वं सर्वत्र प्रसिद्धं, किन्तु आगमरहस्यत्वेन कारमणमलस्यैव जगत्कर्तृत्वं भवति। कारमणमलेनैव सृष्टिर्भवति। अतएव सर्वत्र आगमिकानां मते सर्वज्ञः परमेश्वरस्यैव आपाततः जगत्कर्तृत्वं भवति। निस्त्रैगुण्ये ब्रह्मसिपदे निस्त्रैगुण्ये शिवाय नमो नमः इति तत्र ब्रह्म विष्णु रुद्र इत्यादि पदान् बिभ्रन्नपि परमेश्वरः एभ्यः विलक्षणः विश्वाधिकः परमेश्वरः आदिकर्ता पूर्व प्रपंच संस्थानं स्मृत्वा तद्ददाकारमेव पुनः प्रपंचम सृजति। वेदानपि ये पुनः प्रपंचम सृजति अत्र भवति बीजावस्थापनम् इति। पृथ्वीज्ञानदे बीजावस्थापनं यत् प्रोक्तं तत् प्रपंचस्य पुनः सृष्टिः इति नाम्ना ज्ञायते। वेदान्नपि पूर्वानुवर्ती पूर्वानुपूर्वी विशिष्टान् अनुस्मृत्य पुत्रभूताय ब्रह्मणे प्रयच्छति। अत्र मतान्तरे ब्रह्मणः ललाटात् रुद्रोत्पत्तिः इति शतध्वनीय ब्राह्मणम्, किन्तु आगमिकानां मते रुद्रस्य ब्रह्मणः अपि उत्पत्तिः रुद्रादेव भवति, शिवादेव भवति। अर्थात शिव एव ब्रह्मा तत्र आगमिकानां आगमरहस्ये सद्योजात एव ब्रह्मा भवति। सद्योजातमूर्तिः भगवतः पंचमूर्तिषु सद्योजात ब्रह्मणः रूपं मन्यते। विष्णोः तत्पुरुषः जलमूर्तिः विष्णोर्मन्यते, अग्निमूर्तिः रुद्रस्य मन्यते, वायुमूर्तिः भवति ईश्वरः, वायुमूर्तिर्भवति कस्य तत्पुरुष सद्योजात तत्पुरुष वामदेवः। तदनन्तरम् ईशान आकाशमूर्तिः वामदेवः। तो एवं पुत्रभूताय ब्रह्मणे प्रयच्छति। कथम अवगम्यते? श्रुत्या स्मृत्या च। सूर्या चंद्रमसौ धाता यथा पूर्वमकल्प दिवंच पृथ्वीं चान्तरिक्षमथौ स्वः यो ब्रह्माणं वेदधाति पूर्वं यो वै वेदांश प्रणो तस्मै इत्यादि श्रुतिः स्मृतिः। अथ एव ससर्जादौ तासु वीर्यम् अथासृजत् तदण्डमभवद्धैमं सहस्रांशु समप्रभम्। तु हिरण्यगर्भोत्पत्ति प्रसंगे अथ एव ससर्जादौ तासु वीर्यम् अवासृजत्। तो एवं हिरण्यगर्भोत्पत्तिः तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोक पितामह ब्रह्माणं विदधे पूर्वं वेदानस्मै प्रयच्छति इति श्रुतिः। अत्र स्मृतिः अपि समानार्था एव स्मृतिः अत्र उदाहृता। ततः प्रलयावृत्तौ अपि वेदानां नित्यत्वमेव। तुमैवं वक्तव्यं यत् दैनन्दिन प्रलयात्यये एव वेदानां पुनः सुप्तप्रतिबुद्धन्यायेन ब्रह्मा पूर्वपरेद्युः
पूर्वेद्युः यदधीतं यज्जानाति तत् प्रसुप्तः सर्वं विस्मरयति श्वः भूते पुनः प्रतिस्मरति। तो एवं स्वयं ब्रह्मा एव यत्र प्रविलीयते तत्र प्राकृते प्रलये वेदस्य नित्यत्वं न सिद्ध्यति इति न वक्तव्यं। तत्रापि वेदस्य नित्यत्वं भवत्येव इति एतावता अस्य समाननामरूपत्वात् च आवृतौ अपि अविरोधो दर्शनात् स्मृतेश्च। दर्शनात् अत्र दर्शनात् स्मृतेश्च अविरोधो दर्शनात् तत्र अविरोधः यथा पूर्वम् इति उक्ते यथा इंद्रादीनां यथा पूर्वं पूर्वप्राक्तने कल्पे यथा इंद्रादयः अभूवन् तथैव इदानीमपि इंद्रादीनां सृष्टिर्भवति। तो तत्र वेदानां नित्यत्वे कापि बाधा नायाति। प्राकृतप्रलयावृत्तौ अपि प्राकृतप्रलयस्य आवृत्तौ अपि यत्र तत्र वादिना तत्र पूर्वपक्षेण आशंकितं प्राकृतप्रलये केवलं प्रकृतिमात्रम् अवशिष्यते, तो तत्र वेदानां नित्यत्वं तदानीं न स्यात्। तत्र आगमिकानां मते वेदः तत्र बीजरूपेण तिष्ठति, शब्दब्रह्मावच्छिन्न चैतन्यरूपेण सम्पूर्णम् अशेष वेदराशिः तत्र अवतिष्ठते। तर्हि एव उक्तं ऋजोक्षरे परमे व्योमन् तस्मिन् विश्वे देवा तस्मिन् अधि विश्वे देवा निषेदुः इति ऋचापि वर्तते। तया रीत्या सम्पूर्णं वेदं तत्र बीजरूपेण वेदराशिः यस्मिन् निगर्भीता तया तेन रूपेण निवसति। प्रलयात्यये पुनः द्वितीय परिवृत्तौ किं भवति, यथावत् वेदः और प्रसूतान् अपि यथावत् वेदानां प्रवर्तनं भवति। प्रसूतेषु सर्वरीयन्ते प्रसूतानां तानि एव एभ्यो ददात्यजः। ननु महाकल्पादौ तत्काल सृष्ट्योपयोग्य अभिनवदेवतादि नाम रूप प्रतिपादक मंत्रार्थवाद युक्त पूर्वकल्प विलक्षण वर्णपदवाक्य पूर्वी युक्तान् वेदान् निर्माय ब्रह्मणे प्रायच्छद इति मंत्रार्थवर्णनेपि ब्रह्मणे वेद प्रदानस्य च तत्काल सृष्ट्यर्थत्वम् उपपद्यते इति कुतस्तेषां समान नाम रूपत्वस्य वेद नित्यत्वस्य वा सिद्धिः। तो अत्र मतान्तरे मंत्रार्थवादेभ्यो अवगत्य इंद्रादीनाम् अयं सृजतु इति तदभिप्रायेण समान नाम रूपत्व इति पक्षे केनचित् अत्र कश्चित् प्रत्यवस्थितः समान नाम रूपत्वं तु न सिद्ध्यति। समान महाकल्पादौ मंत्र नाम रूप प्रतिपादक मंत्रार्थवाद युक्त पूर्वकल्प विलक्षण वर्णपदवाक्य यथा अकल्पयत नाम पूर्वकल्पे विलक्षण वर्ण पदवाक्य तदानुपूर्वी युक्तान् वेदान् निर्माय ब्रह्मणे प्रायच्छत। तो अत्र मंत्रार्थ वर्णे स्वदम यदि मंत्रार्थ आनुपूर्वी तत्र मंत्राणाम आनुपूर्वी अर्धवाद इत्यादि पूर्वकम विलक्षण पूर्व प्राक्तने ततोपि पूर्वतरेभ्यः विलक्षणं पदवाक्य तदानुपूर्वी युक्तान् वेदान् निर्माय ब्रह्मणे प्रायच्छत। तत्र मंत्रार्थ वर्णनेपि ब्रह्मणे वेद प्रदानस्य तत्काल सृष्ट्यर्थत्वम् उपपद्यत इति कुतस्तेषां समान रूपत्वस्य वेद नित्यत्वस्य वा सिद्धिः। अत्र उच्यते, ये प्रश्नं सम्यक् अधिगतं बॉबी भट्ट जी पूर्वपक्षस्य। वेद नित्यत्वं समान नाम रूपत्वस्य वेद नित्यत्वस्य सिद्धिः कथं स्यात्। तत्र यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै। तो तत्र वेदान एवं विधान मंत्रार्थवाद आनुपूर्वी पूर्वकल्प विलक्षण पूर्वकल्पात विलक्षण वेद पदवाक्यादीन सृष्ट्वा निर्माय
ब्रह्मणे प्रायच्छत। तो अत्र ये किम् अपौरुषेयत्वम् अन्येपि अन्यैः अपि कैश्चित् अपौरुषेयत्वं न स्वीक्रियते वा? पुरुषकर्तृत्वं नैयायिक व्यतिरिक्त मीमांसकैकदेशिनः अपि वेदानाम् अपौरुषेयत्वं न इच्छन्ति। भवितुमर्हति आचार्य। पुरुषकर्तृत्वम् अत्र उक्तं नारायणेन निर्माय ब्रह्मणे प्रदत्तं। नारायणेन प्राक्तनकल्पविलक्षणं वेदः आनुपूर्वी मंत्रार्थ किं भवति मंत्रार्थवाद इत्यादि मंत्रार्थवाद युक्त पूर्वकल्प विलक्षण वर्णपदवाक्य तदानुपूर्वी युक्तान् वेदान् निर्माय ब्रह्मणे प्रायच्छत्। अतएव कथं वेदस्य नित्यत्वं वा सिद्ध्यते? नाना समान नाम रूपत्वस्य वेद नित्यत्वं जी प्रतिमन्वन्तरं चैषा श्रुतिरन्या विधीयते इत्यपि वाक्यं मिलति कुत्रापि। धृतमस्ति तत्र न्यायसिद्धान्तमुक्तावल्यां पौरुषेयत्वपक्षे प्रतिमन्वन्तरं चैषा श्रुतिरन्या विधीयते। अस्मिन् पक्षे इदं वाक्यं योजयामि। तो समान नाम रूपत्वम् अत्र न भवति, वेदस्य नित्यत्वम् अपि भङ्ग्या न सिद्ध्यति। यदि समान नाम रूपत्वाभावे वेदस्य प्रति प्रलयात्यये वेदः नूतनं भवति। आनपूर्वी भेदः स्यात् समान नाम रूपत्व भक्तुमर्हति। सूर्याचन्द्रवसो धाता यथा पूर्वं कल्पयत् तर्हि आकृतीनां तादृशरूपेण नित्यत्वात् शब्दभेदेऽपि अर्थभेदः न भवितुमर्हति इत्येवं केवलं कथयामि आचार्य। देव ऋषि मनुष्य तिर्यक् स्थावरादि भावः तावत् कर्मानुष्ठान फलम् इति तदुपरि अपि बादरायण इति सूत्रे वर्णितम्। फलवैचित्र्या अन्यथानुपपत्त्या च तथैवाभ्युपगन्तव्यं। ततश्च यैरमहेन्द्रवरुणकुबेरादिभावश्च वसिष्ठविश्वामित्रभावात् ऋषिभावस्य ब्राह्मणक्षत्रियादि मनुष्यभावस्य वा प्रापकत्वेन वेदविहितानि यज्ञाध्ययन दानतपांसि उपासनानि यथा विधिः तत्तद्भाव प्राप्ति संकल्प अनुष्ठितानि त एव महाप्रलयानंतर भाविन्यामपि सृष्ट्यावृत्तौ इंद्रादिभावं प्रतिपद्यन्ते। यैः गवाश्व गज धनधान्य गृहक्षेत्रारामादि प्रापकत्वेन वेदविहितानि तानि अनुष्ठितानि तद्भोग्यतया तिर्यञ्चः स्थावराश्च जन्म प्रतिपद्यन्ते। ये चानुष्ठातारः तस्मिन् कल्पे प्रचरद्भिर्वेदवाक्यैः तत्तत्कालवर्तिनाम् इन्द्रादीनां दिव्य विग्रह ऐश्वर्य महाभोगादिकं वसिष्ठादीनां दिव्यज्ञानमाहात्म्यादिकं च यादृगवर्णितं प्रत्यक्षादिभिश्च ब्राह्मक्षत्रियादीनां विशिष्ट देश जाति कुल रूप आयु श्रुत वित्त सुख तेजसां मुक्ति पर्यंत सकल पुरुषार्थ संपादन अधिकारवतां वैशिष्ट्यं गवाश्वादीनां दोहन वाहनादि कृत्य तदुपयोगी संस्थान विशेषादिकं च यादृशम् अवगतं तादृशमेव प्राप्तव्यतया संकल्पयन्ते नान्यथा। यथावगत इष्ट साधन विषयत्वादिछायाः तस्मिन् कल्पे प्रचरद्भिर्वेदवाक्यैः तत्कालवर्ति देव ऋषि मनुष्यादिवाचक पदवद्भिः तत्तत्सजातीय देवभावादि प्राप्तिः साधनत्वेन यज्ञादीनाम् उपासनानां च विधानात् च तथा च संकल्पीयस्य नानात्वं नानानाम रूपत्व निषेधेन वेदानां नित्यत्व विषये शंका अत्र निराक्रियते।
तथा च तथा संकल्प पूर्वम अनुष्ठितानां कर्मणां फलतया भवन्ति देवादि सृष्टिः पूर्वकल्पस्थित देवादि समान नाम रूप स्वभाव प्रभावैश्च भवन्ति ततो वेदानाम् उक्त रूपं नित्यत्वं च सिद्ध्यति। पूर्वस्मिन् कल्पे यैः वेदवाक्यैः इन्द्रादीनाम रूप प्रभावान् अवगत्य तद्भाव प्राप्तये कर्मणि अनुष्ठितानि ते तत्समान वर्ण पद वाक्य तदानुपूर्विकैरेव वेदैः पूर्वकल्पस्थितैः स्थित इंद्रादीनां नाम रूपे स्मृत्वा चतुर्मुखेन महाप्रलय व्यवहितायां पुनः सृष्ट्या वृत्तौ तत्तद समान नाम रूपादि रूपादिशाली इंद्रादिभावेन ते सृष्टा इति अंगीकर्तव्यत्वात् कर्तव्याद् अन्यादृश वेदैः तन्नाम रूपानुसंधाना संभवात् मंत्रकृतो वृणीते पितॄणां पितामहानां मातॄणां मातामहानां आचार्याणां प्राचार्याणां संहिताकार पदकार सूत्रकार ब्राह्मणकाराणाम् इत्यादि श्रुति प्रसिद्धाः ये कल्पादौ अनधीत वेद मंत्र ब्राह्मणादि दृष्टारः तैः पूर्वस्मिन् कल्पे तेषां तत्कालवर्तिनां वशिष्ठ विश्वामित्रादीनां यद्यन मंत्र भाष्यादि दृष्टॄणां तत्तद मंत्र ब्राह्मणादि दृष्टत्व प्रयुक्त वैभव विशेषवतां पदम् अपेक्षा कर्माणि अनुष्ठितानि ते पुनः सृष्ट्यावृत्तौ तत्तद मंत्र ब्राह्मणादि दृष्टि समान नाम रूपत्वेन तदृष्ट मंत्र ब्राह्मणादि समान वर्ण पद तदानुपूर्वी ब्रह्म ब्राह्मणादि दृष्टत्वेन च स्रष्टा इत्यंगीकर्तव्यत्वात् च इत्याशयः। यद्यप्येष एव ससर्जादौ इति मनुस्मृतौ ब्रह्मसृष्टिमात्रमुक्तं न तु ब्रह्मणे वेद प्रदानं तथापि वाक् पश्चात् लिखित स्मृत्यनुसारेण तत्रापि तथापि सृष्ट्युपयोगी प्रदानम् अपि सिद्ध्यति इत्याशयः। मनुना यो ब्रह्माणं यो वै वेदांश प्रहिणोति तस्मै इति पदं मनुना न प्रयुक्तम्। एवमेव तथापि प्राक पश्चात लिखित और श्रुति स्मृत्यनुसारेण लिखितं मन्ये श्रुति स्मृतिरेव भवति तथापि श्रुति स्मृत्यानुसारेण तत्रापि सृष्ट्युपयोगी प्रदानम् अपि सिद्ध्यति इत्याशयः। एवं देवानां ब्रह्म विद्यासु अधिकारः समर्थितः। तत्र मधुविद्यादीनां ब्रह्मविद्यात्वात् तेषु देवानां नाधिकारः इति जैमिनेर्मतं मनूद्य तेष्वपि ब्रह्मविद्यात्वसमर्थनेन तन्मतनिरसनार्थं मध्वादिषु वसंभवात् इत्यादि सूत्रत्रयम् अग्रे भविष्यति। ये मध्वादिषु इति मध्वादिषु अधिकार संभवाद अनधिकारं जैमिनिः। तो देवानाम् अधिकारः उपासनासु देवानां ब्रह्म विद्यासु अधिकारः समर्थितः। अधिकारः तत्र प्राचां पक्षे तो भवति अधिकारः नाम कर्मसु अधिकारे सति एव उपास्तौ अधिकारः, उपासनायाम् अधिकारे सति एव ज्ञाने अधिकारः, ब्रह्म विद्यायाम् अधिकारः, येषाम् अन्योन्यधिकारे तारतम्यं भवति। किन्तु अत्र साक्षात् ब्रह्म विद्या कर्मसु देवानां क्वचित् अनधिकारः अपि स्वीक्रियते। विग्रहवत्वे सति अपि अविग्रहवत्वे विग्रहादीनाम् अभावे सति अपि कर्मसु अनधिकारः। तत्र ये नागता अत्र किं नामधेय देवेन्द्र महाभाग एभ्यः येषां तु लिखितम्। और विद्यायाम् अधिकारः विद्यया देवलोक प्रतिपत्तिकरः इति उक्त्या देवलोक प्रतिपत्तिकरः विद्याया तु तत्र येन
तत्र विद्या भवति साध्यं देवलोक साधनं देवलोके प्रतिपत्तिर्भवति साध्यं। तो साध्यं तत्र साधनात् पूर्वं साध्यं न भवितुमर्हति। न हि साधनमन्तरेण साध्यत्वोपपत्तेः। साध्यत्वं साधनमन्तरेण न उपपन्नम्। एवमेव देवतानाम् उपासनादौ अपि अधिकारः न भवति। देवलोके देवलोकप्रतिपत्तिकरः, किन्तु अत्र केषाञ्चित् देवतानां तत्र उपनिषदादौ क्वचित् एवम् आख्यायिकाः सन्ति यत्र देवाः अपि ब्रह्मचर्यं मध्युवासाध्युवास इत्यादि रीत्या इन्द्रादीनामपि गुरुकुलवासादि नियमोपेतं ब्रह्मविद्यायाम् अधिकारः तत्र स्वीकृतम्। ये भवतां मते एवं देवानां ब्रह्मविद्यासु अधिकारः समर्थिताः, अत्र भवता किं प्रोक्तं देवलोकः दिव्यत्वं देवभाव देवलोक प्रतिपत्तिकरः भवति उपासना, प्रतिपत्तिकरी उपासना। तो तत्र उपासनायां पुनः येषां तत्र किं भविष्यति, पिष्टपेषणं भविष्यति। तत्र मनुष्यादयः सन्तः उपासना बलेन ते दिव्यलोकं प्रतिपन्नाः, देवलोकं प्रतिपन्नाः। तो पुनः तेषां मनुष्यादिवत् किम् उपासनासु अधिकारः तत्र किं युक्तिसङ्गतं न वा? अधिकृतस्य योगक्षेमो भवति। तद् योगो प्राप्तः पूर्वरूपः यत् किमपि फलत्वेन तस्य संरक्षणार्थं क्षेमार्थम् उपासना कर्तुं शक्यते। पुनश्च तत्रापि अतिशयात् स्व अपेक्षया अधिके फले उपासनया प्राप्तुं देवैरपि कर्तुं शक्यते। अतः तारतम्यात् अतिशयेन तत्र उत्तरफलस्य प्राप्तौ अपि तत्र तेषाम् अधिकारः कल्पयितुं शक्यते। किञ्च निर्विण्णाः सन्तः ते ब्रह्मविद्यायामपि तत्र संलग्नुम् इच्छन्तः तत्रापि उपासनापूर्वक अधिकारिणः भवितुम् अर्हन्ति। मधुविद्यादीनां ब्रह्मविद्यात्वात् तेषु देवानां नाधिकारः इति जैमिनेर्मतम् अनूद्य तेषु अपि ब्रह्मविद्यात्व समर्थनेन तन्मतनिरसनार्थं मध्वादिषु असंभवात् इत्यादि सूत्रत्रयम्। मध्वादिषु असंभवात् अनधिकारं जैमिनिः ज्योतिषी भावात् च भावं तु बादरायणो अस्ति हि। तो येषां त्रयाणां तत्र सहैव अध्ययनं भवति। तस्य श्वः विचारः भविष्यति। भोविभट् जी, प्रणम्यन्ते स्वामीचरण। भवतां पुरतः वर्तते किं नाम चिदगगनचन्द्रिका। जी स्वामीचरण। तो श्राव्यताम् एकं श्लोकं श्राव्यतां चिदगगनचन्द्रिकायाः। अन्तिमं किमधीतमासीत् स्मर्यते न वा? दृश्यामि स्वामीचरण। यत्र काले दशते करा स्थिता। जी 150 श्लोकं वर्तते स्वामीचरण। 50तम शताधिक 150 द्विशताधिक 150तमं पठ्यताम्। जी। यत्र काले दशते करा स्थिता द्वे च यान्त्युदयमप्यमूर्तयः तन्नवाश्रयसि सर्वतः परं त्वं प्रकाश शिवचन्द्रिका सती। त्वं प्रकाश शिवचन्द्रिका सती। हे भगवती, यत्र ते दशकराः यथा व्यष्टिशरीरे शब्दस्पर्श श्रोत्रत्वक् चक्षुरसना जिह्वा घ्राण वाक्पाणिपादः पाद उपस्थवायुः और आहत्य मन बुद्धि इति आहत्य कति भवन्ति? 12। जी। अनाहत चक्रे 12 दलेषु 12 कर्णेन्द्रियाणि भवन्ति और चित् सूर्ये भवति 12 वर्णाक्षराणि षण्ढवर्ज्या मात्रकाः अकारादि मात्रकाः भवन्ति। तो दशकराः स्थिताः भगवत्या किम् आसीत्?
किं वदति नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिका। तो आस्य पाददशकां दश भुजादि दशकरा या भगवती भवति और आहत्य द्व्यधिकं भवति द्वादशकरा द्वादश भुजा। तो तादृशीं भगवतीं शिव यदानीं भगवती शक्त्यात्मिका सूर्य संबंधिनी भवति द्वादशकरात्मिका द्वादश रश्म्यात्मिका द्वादश कलात्मिका यदानीं भगवती भवति तदानीं सूर्यः चिच्चन्द्रमयः भवति। तो सा चिच्चन्द्रमयी स्वप्रकाशयसि प्रकाशमय प्रकाश शिव चंद्रिका किं वर्तते? त्वं प्रकाश शिव चंद्रिका सति। त्वं प्रकाश शिव चंद्रिका सति। त्वं प्रकाश अर्थात तदानीं त्वं अन्यथा भगवत्याः चंद्रिका चंद्रयोरिव अविनाभावः वर्तते। चंद्रस्थानस्य सप्रकाशात्मनः शिवस्य चंद्रिकारूपिणी भगवती वर्तते इत्येवस्य अंतिम पंक्तेः अभिप्रायः एवमेव। द्वितीयं पठ्यताम्। शान्तमम्ब यदभिन्नमम्बरं यत्प्रकाशघनमप्यपोह्यते यद्वयोभयपदातिरोचनाद् यत्र मुक्तिनिकरो निलीयसे। शांतम अर्थात अंबरे यद्यपि शांतातीति कला भवति शांतमं यदम अदम यदंबरः पठ्यताम्। शान्तमम्ब यदभिन्नमम्बरम् अभिन्नमंबरम सर्वव्यापकत्वात् आकाशस्य तत्र शांतं यत् अभिन्नम अंबरम तव आकाशात्मकं सर्वव्यापकं रूपं यत्प्रकाशघनमप्यपोह्यते यत्र प्रकाशघनम् अपि अपोह्यते प्रकाशघनसारता अपि यत्र न प्रविशति तत्र सूक्ष्म चिदंबरस्य चिदगगनस्य प्रकाशघनसारतायाः अपि व्यापकत्वात् यद्वयो प्रकाशघनसारताम् व्यपोह्यते। जी अग्रे यद्वये उभयपदातिरोचनात् यद्वयोभयपदातिरोचनात् उभयोः अर्थात आकाशात्मनः प्रकाशघनसारतायाः अतिरोचनात् एत प्रकाशघनसारताम् अतीत्य और आकाश सर्वव्यापक शांत अंबराकृतिम् अतीत्य भगवत्याः यद्विलक्षणं रूपं यत्र मुक्तिनिकरो निलीयसे यत्र मुक्तिनिकरः लिलीयसे। मुक्तिनिकरः मोक्षलक्ष्म्याः या काचन रश्मयः भवन्ति मुक्तिनिकरः तत्र लिलीयसे तत्र क्व नीयते न बद्धो न च वा मुक्तः इत्येव परमार्थता। ततः पूर्वं बद्धमोक्ष कल्पना अपि वर्तते। ततः पूर्वं अहं बद्धः शक्तिपातादिभिः छिन्नपाशः छिन्नपाशः अपाकृत मलः अहं मुक्तः स्याम् इति विकल्पः वर्तते। किन्तु यदानीम् अम्बरात् सर्वव्यापकात् चिदम्बरात् प्रकाशघनसारात् अतीतां भगवतीं स्वात्माभेदेन विमृशति तदानीं तस्य मुक्तिनिकरः प्रलीयसे। तत्र मुक्तिनिकरः मुक्तेः मुक्तिनिकरः नाम तत्र यतो हि कश्चित् बद्धः नास्ति बन्धमोक्षकल्पनायाः अपि अतीतत्वात् तत्सर्वं प्रविलीयते तस्य कल्पना अपि नावशिष्यते। ये अस्य केवलं ये श्लोकस्य भावार्थः अस्माभिः प्रोक्तम्। अस्य निगूढोऽभिप्रायः श्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्ध्येतवे सच्चिदानंद रूपाय शिवाय परमात्मने नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासिने। प्रणम्यन्ते स्वामी चरणं। आचार्य प्रणम्यन्ते स्वामी नमः नमो नारायण। नमो नारायण। श्री गुरुभ्यो नमः।
नारायण। नहीं किसकी चाची का फोन है? एक किसका फोन है? दादी का। और मैं ले लूं? प्लीज मेरे को दे दो। मेरे पास है नहीं। बाहर से लाएंगे? कहाँ से लाएंगे? बैठा तू खा रोटी जब खाई ना मैं अभी सबके साथ ही खाऊंगा। तो हमें तो ले ले खाए रखी। जी देखो जी दीदी को नोटो